गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः। स्थितः स कमलोद्भवस्तव किनाभिपङ्केरुहे कुतः विदितमम्बुतौ उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशं विसृत्ताननं चतुर्वदनतामगात् विकसदष्टदृष्ट्यम्बुजाम्। महानवविकूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं दुनालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदितमम्बुजं समजनीति चिन्तामगात्। अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नाळरन्ध्रात्मना स योगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कळेबरं दृष्टवान्। ततः सकलनालिका विभरमार्गगो मार्गयन् प्रयस्य सदवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमातते भवदनुग्रहैकाग्रही। तदेन परिवत्सरेत् दृढसमाधिबन्धोलसत् प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरिदुष्टधीर्भुजगभोगभागाश्रयम्। किरीटमुकुटोल्लसत् कडकहारकेयूरयो मणिस्फुरितमेकलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं कलदलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम्। श्रुतिप्रकरदर्शित प्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुभैषिदिष्ट्यादृशोः गुरुष्वदीयमासु मे भुवननिर्मितौ कर्मणाम् इति त्रिहीनवर्णित स्वगुणपत्न्या पाहि माम्। लभस्व भुवनत्रयी रसनदक्षदामक्षदा गृहाणमदनुग्रहं गुरुतपश्च भूयो विते भवद्वकिल साधनी मयि च भक्तिरत्युत्कटेति उदीर्य किरमातदाः उदितसेदसं वेदसम्। सदं कृततपास्तद सकलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मतिबलं च पूर्वादिकम् उदीर्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भित पवनपादसी भीतवान्। तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रभवृते प्रजानिर्मितौ तदा वितकृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोषितैरीषितैः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। श्रीहरये नमः।